वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अल्पाक्षरं संदिग्धं अल्पाक्षरमसन्दिग्धं सारवद्विश्रुतोमुखम् सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। अस्तोभमदवद्यं च अस्तोभमनवद्यं च सूत्रं सूत्रं सूत्रविदो सूत्रविदो विदुः विदुः। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तदुक्तानां चिन्ता उक्तानुक्तदुरुक्तानां चिन्ता यत्र यत्र प्रवर्तते प्रवर्तते तं ग्रन्थं वार्तिकं प्रागुः वार्तिकज्ञामनीषिणः तं तं ग्रन्थं ग्रन्थं वार्तिकं वार्तिकं प्राहुः प्राहुः वार्तिकज्ञामनीषिणः वार्तिकज्ञामनीषिणः। प्रत्ययाशिवसूत्राणि आदेशागमस्तथा प्रत्यया शिवसूत्राणि शिवसूत्राणि आदेशा आदेश आगमास्तथा आगमास्तथा। धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः धातुपाठो धातुपाठो गणपाठ गणपाठः उपदेशात् उपदेशः प्रकीर्तिता प्रकीर्तिताः। अथ तृतीयोऽध्यायः द्वितीयः पादः अथ अथ तृतीयोऽध्यायः तृतीयोऽध्यायः द्वितीयः द्वितीयः पादः पादः। एकशततम सूत्रम्। अन्येष्वपि दृश्यते अन्येष्वपि दृश्यते निष्ठा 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 सुयजोर्वणिप् सुयजोर्वणिप् सूर्यजोर्निप जीर्यते रतृण् जीर्यते जीर्यते रत्रिन् रतृन् छन्दसि लिट् छन्दसे लट् लिटः नज्वा ऋतः कानज्वा काजङ्गा क्वसु च क्वसुश्च वसुश्च वसुश्च भाषायां सदवसश्वः भाषायां भाषायां सदवसश्रुवः सदवसश्रुवः। उपेयी वाननाश्वाननुवाच ननु चानश्च उपेयीवाननाश्वाननूचानश्च उपेयीवानश्वाननूचानश्च उपेयी वाननाश्वाननु चानश्च उपेयीवाननाश्वाननूचानश्च उपेयीवाननाश्वाननूचानश्च लुङ् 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 अनद्यतने लङ् अनद्यतने अनद्यतनेलम् लङ् अभिज्ञावचने लृट्
अभिज्ञावचने लट् अभिज्ञावचने लुट् न यदि न यदि विभाषा साकाङ्क्षे विभाषा साकाङ्क्षे विभाषासाकाङ्क्षे परोक्षे लिट् परोक्षे परोक्षे लट् लुट् अशश्वतोर्लङ् च अशश्रतोर्लञ्च शतोर्लङ् च प्रश्ने चासन्नकाले प्रश्ने चासन्नकाले चासन्नकाले लट् स्मे लट्स्मे लट्स्मे अपरोक्षे च परोक्षे च ननो पृष्ठप्रतिवचने ननो ननौ पृष्ठप्रतिवचने पृष्ठप्रतिवचने नन्वोर्विभाषा नन्वोर्विभाषा पुरीलुङ् चास्मे पुरिलुङ् चास्मे चास्मे वर्तमाने लट् वर्तमाने लट् लट् लटशत्रशान चावप्रथमा समानाधिकरणे ततः शतृशन चावप्रथमा समानाधिकरणे सम्बोधने च सम्बोधने च अचिष्णु धातु ब्रुवं योर्यङ् अचिष्णु धातु ब्रुवां युवोरिं वाङ्गो रिंशयग्लिंशु रिंशैर्लिंशो ऋतयधातोः ऋत इद्धातोः वा भ्राशब्लाश प्रमुक्रमुक्लमुत्रसि त्रुटि लशः वा भ्राश ब्लाश प्रमुखमुत्रसि तृतीलशः दुपू धूपविक्षिपनिपनिभ्य आयः उपूधूपविक्षिपणिपनिभ्य आयः इषुगमियमां छः सुगम्यमां छः वाग्राद्मास्तां नाद्दान् दृश्यर्ति सर्ति शतसदां पिबजिग्रधमतिष्ठमनयच्छ पश्यर्च्छ दोषीयसीदाः वाघ्राद्मास्था नादान्द्रेष्यर्थि सतीर्षदसदां पिबजिघ्रधमतिष्ठमनयच्छ पश्यर्च्छ दावशीयसीदाः गर्गीजा वै वृदि वष्टि विच्छति वृश्चति पृच्छति भृज्यति नाम इति च ग्रहीज्यावैव्यधिवष्टिविच्चति वृश्चति पृच्छति मृज्यति नाम इति च शे मुचादीनाम् शेमुचादीनां शेतुम्पादीनामुपसङ्ख्यानं कर्तव्यम् क्षेत्रिम्फादीनामुपसङ्ख्यानं कर्तव्यम् तुद् आदिः यस्य गणस्य सह गणः तुदादि गणः तुदादि गणे एकशत अधिक चिन्तयामि एकशत एव अधिकधातवः सन्ति तुदादीनां विशेषः यत् श प्रत्यये पदे शित्वात् सार्वधातुक प्रत्ययः अतः शित् सार्वधातुकत्वात् अपित्वात् ङित्वत् अङ्गकारी न भवति किन्तु कानिचित् विशेषानि अङ्गकार्याणि सम्भवन्ति यथा शेमुचादीनाम् इति सूत्रमस्ति कुत्र अस्ति इति दोनुं धातोः कुत्र अस्ति तत्र सप्तम अध्यायस्य प्रथमपादस्य चिन्तयामि
पंचाशत्तमः सूत्रम् 7158 इति तो नुम् धातोः अस्ति किल तत्र एव अस्ति शेमुचादीनां शेमुचादीनाम् इत्युक्ते शे कुत्र अस्ति श गणविकरणप्रत्ययः कस्य गणस्य त्वदादिगणस्य एव मुचादिगणानां मुचादिगणधातूनां नुम् भवति धातुः कुत्र अस्ति अस्मिन् गणे एव यदा यजादि सम्प्रसारण यजादि धातवः द्वादिगणे अस्ति तद्वत् अत्रापि एकः अन्तर्गणः अस्ति मुषादि अन्तर्गण तत्र शे श इति प्रत्ययः तत्र भवति नुम् आगमः भवति शे मुचादीनां नुम् न तो इदित्वात् यद्यपि धातुः न इदित् तथापि षित् प्रत्यय श परे न तो षित् श परे गणविकरण प्रत्यय परे नुम् भवति अतः तेन किम् यद्यपि धातुः न इति तथापि नुम् इत्युक्ते अनिदित् धातुः अनिदित् धातुः तस्य येन सूत्रेण शेमुचादीनां सूत्रेण नुम् आगमः भवति तर्हि किं भवति तस्य अन्येषु अन्यः प्रत्ययः परः भवति उदाहरणार्थं त अथवा तवतु कोऽपि किति ङिति प्रत्यये परे तत्र किं भवति अनिदितः अलः उपधायां ङिति तेन नकारस्य लोपः 6424 मया उक्तं तत्सूत्रं मुख्यसूत्रं हलन्त धातूनां अनिदित अलन्त धातूनां उपधा नकारः लोपः भवति किति ङिति प्रत्यये परे इति एतावत् सम्बन्धः वर्तते तद् द्रष्टुं शक्यते इदितोः नुम् भवति इदि धातोः नुम् बट किन्तु अत्र यद्यपि धातुः न इति तथापि शाप्रत्यये परे धातोः तदेव निमित्तं भवति नुम् आगमस्य नुम् आगमे तदेव निमित्तं भवति अत्र नुम् भवति तस्य नकारस्य यदा कित् ङित् प्रत्यये परे उपधनकारस्य लोपः अपि भवति इति सम्बन्धः वर्तते तद् एकः विशेषः अस्य गणस्य तद्वत् अन्यविशेषः ऋकारान्त धातोः विषये भवति ऋतः धातोः वयं जानीमः यद्यपि किमपि निमित्तं नास्ति तथापि ऋकारान्त धातोः किं भवति इकारादेशः इकार इत्युक्ते रेपः अपि अनुबध्यते रेपः अपि अतः इर् आदेशः भवति ऋत धातोः ऋकारान्त धातूनां तत्र रस्व ऋकारान्त धातोः किं भवति शप् प्रत्यये परे तत्र ऋङ् आदेशः भवति ऋङ् आदेशः यथा अस्माभिः दृष्टम् इति चिन्तयामि कर्मणि प्रयोगे कृ धातोः रूपं क्रियते यक् प्रत्यये परे ऋकारस्य ऋङ् आदेशः तद्वत् श प्रत्यये परे ऋङ् आदेशः ऋकारस्य ऋतः इद्धातोः इति सूत्रेण निमित्तं विना अपि ऋकारान्त धातूनां इर् आदेशः रस्व ऋकारान्त धातोः श प्रत्यये परे ऋङ् आदेशः ङित्वात् सर्वस्य स्थाने भवति ऋङ् आदेश ऋकारान्त धातूनाम् अतः रस्व ऋकारान्त धातूनां दीर्घ ऋकारान्त धातूनां यानि अत्र कार्याणि विषये अङ्गकार्याणि उक्तानि अङ्गकार्यं तद्वत् यदि धातुः इकारान्त इवर्णान्त धातुः अथवा उवर्णान्त धातुः अजादि प्रत्यये परे श इत्युक्ते श तस्य अनुबन्ध अपनयन अ एव इत्युक्ते अजादि प्रत्ययः एव अतः अजादि प्रत्यये परे असंयोगपूर्वस्य अथवा एकाचः अङ्गस्य धातोः इवर्णान्त धातोः इयङ् आदेशः उवर्णान्त धातोः उवङ् आदेशः एतत् सूत्रं पूर्वमपि अस्माभिः दृष्टं पुनः द्वितीयवारम् अपि विस्तारेण दृष्टम् अचिष्णु धातुभ्रवः
अतः नुम् आगमः शेमुचादीनाम् इति सूत्रेण इयङ् आदेशः अचिष्णु धातुपूर्वम् इति सूत्रेण ऋकारान्तधातूनाम् इरादेशः ह्रस्वऋकारान्तधातूनां रिङ् आदेशः अन्ये ये यानि सूत्राणि वर्तन्ते तत्तु अस्माभिः पूर्वं दृष्टमेव वा भ्राशब्लाश इति अत्र अस्मिन् सूत्रे तुदादिगण धातुः वर्तते यदा त्रसि त्रुटति त्रुटतः त्रुटन्ति तुदादिगण धातुः गुपु विचि धातुः तदपि तुदादिगण धातुः पूर्वम् अस्माभिः दृष्टम् इषुगमीयमां चः इषु धातुः इषु इच्छायां तदपि अस्मिन् गणे वर्तते गम् धातुः तु प्रथमगणे यम् अपि तत्र एव इषु धातुः तदपि दृष्टमेव तद्वत् माग्र इति एतेषां धातूनाम् आदेशः पा पिब जिग्र एते आदेशाः भवन्ति कदा शप् षित् प्रत्यये शिति परे तत्र अपि शीय तथा सद् इति तुदादिगण द्वौ धातु स्तः अत्र तद्वत् एतत् किम् एतानि एते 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 एतत् सूत्रेण एतेन सूत्रेण किम् उक्तं कीदृशं सूत्रम् एतत् सम्प्रसारणम् एतेन सूत्रेण सम्प्रसारणं भवति कदा भवति कितिङ् इति प्रत्यये परे कितिङ् इति प्रत्यये परे केषाञ्चित् धातूनां सम्प्रसारणं भवति अत्र विचति वृश्चति पृच्छति भृज् भृज् भ्रश्च धातु एतेषां सम्प्रसारणम् एते धातवः कुत्र वर्तते तुदादिगणे एव अतः तुदादिगणः तुदादिगण धातोः विषये एतानि सूत्राणि एव सन्ति तत्रापि बहूनि सूत्राणि पूर्वमपि दृष्टानि एव अतः तुदादिगणस्य कृते रिंश यङ्लिङ्षु एतत् सूत्रं शेमुचादीनाम् इति द्वे विशेष सूत्रे एव स्तः अन्यानि यानि सूत्राणि वर्तन्ते तद् अस्माभिः पूर्वं दृष्टानि एव अवगम्यते अंडर्स्टाण्ड् all the other sutras already we have seen nothing new only these two इदानीं पश्यामः प्रथमं किञ्चित् अभ्यासं कृत्वा तदनन्तरं रिंश यङ्लिक्षु सूत्रं पश्यामः इदानीम् अदुपदा ऋतुपदा उदुपदा सर्वं दृष्टम् इदानीं किम् अस्ति मृण् ऋत् उपदा धातवः गतवर्गे अस्माभिः मृण् इति धातुपर्यन्तं दृष्टवन्तः मृण् धातुः इदानीं मृण् धातुः इदानीं वाचस्पति भवान् वदतु धातुः श्रुति ईदिद् धातुः ईदिद् ईकारस्य अत्र तेन विशेषकार्यं न भवति किन्तु निष्ठाप्रत्यये विशेष तत्र विशेषः अस्ति अन्यः विशेषः अस्ति तत्र ईदिद् धातुः निष्ठायाम् इत्थः न भवति अनिट् भवति भवतु श्रुति इति धातुः तस्य रूपं श्रुत परस्मैपदी धातुः हिंसा तथा हिंसा शन्तनयोः अर्थे प्रयुज्यते भवान् वदतु लट्लकाररूपाणि लङ्गरूपाणि अपि लोट् अपि लिङ् अपि लिङ् च वदतु त्रितति चिरुतति चिरुततः त्रितति त्रिततः त्रितन्ति त्रितसि त्रिततः त्रितता त्रितामि त्रितावः त्रितामः लङ् रूपम् अत्रितात् अत्रितताम् अत्रिचन् अत्रितः अत्रिततम् अत्रितः अत्रित अत्रितम् अत्रिताव अत्रिताम
त्रिततु त्रिततां त्रितन्तु त्रिततं त्रितता त्रितानि त्रिताव त्रिताम त्रितेत् त्रितेतां त्रितेयुः त्रितेः त्रितेतं त्रितेता त्रितेयं त्रितेव त्रितेम राम तृप् धातुः तृप्तौ तृप्तौ इति अर्थे तृप्तिः वदतु त्रिपति त्रिपति त्रिपतः त्रिपन्ति त्रिपसि त्रिपतः त्रिपथ कृपया भवतः स्वरः अति सूक्ष्मः अस्ति श्रोतुं न शक्यते क्षम्यताम् त्रिपति त्रिपतः त्रिपन्ति त्रिपसि त्रिपतः त्रिपथ त्रिपामि त्रिपावः त्रिपामः अत्रिपत् अत्रिपताम् कृपया उच्चैः वदतु उच्चैः अत्रिपत् अत्रिपत् yes hello yes adya now is better no yes अत्रिपत् अत्रिपताम् अत्रिपन् अत्रिवगः अत्रिपतम् अत्रिपत अत्रिपम् अत्रिपाव अत्रिपाम त्रिपतु त्रिपतां त्रिपन्तु त्रिपतं त्रिपत त्रिपाणि त्रिपाव त्रिपाम त्रिपे त्रिपेतां त्रिपेयुः त्रिपेः त्रिपेतं त्रिपेत त्रिपेयं त्रिपेव त्रिपेम तद्वदेव एतदपि दृप् धातुः द्रुपति अद्रुपत् द्रुपतु द्रुपेत् भवतु वाचस्पति रुभ हिंसायां धातुः रुप् रुप् धातुः हिंसायां वाचस्पति वदतु किं रूपम् ऋप्पति अत्र अरिपत् अरिपत् अरुपत् अर्पत् आर्पत् yes अर्पत् ऋपतु रिपेट राम द्रवी ईदि धातुः ईदि धातोः इट्टागम निषेधः निष्ठा प्रत्यये विषये निष्ठा प्रत्ययस्य इट्टागम निषेधः भवति द्रवी ग्रन्थे द्रिपति द्रिपति अद्रिपत् अद्रिपत् द्रिपतु द्रिभेत् स्पृश धातुः अस्मिन् गणे वर्तते स्पृश स्पृश टू टच शब्द स्पर्श रूप रस गंध स्पर्श वायोः गुणः किल स्पर्श गुणात्मकः वायुः स्पृश अस्मिन् गणे एव वर्तते संस्पर्शने स्पृश धातोः स्पर्शति इति रूपं नास्ति स्पर्शति इति रूपं नास्ति स्पृशति एव किल ऋतादिगणे वर्तते कथं स्पर्शति इति बहुभिः विद्यार्थिभिः स्पृश धातोः रूपाणि यदा अहं
पृच्छामि ते वदन्ति स्पर्शति स्पर्शतः गुणकार्यं भूत्वा स्पर्शति इति त्वदादिगणे वर्तते कथं स्पर्शति स्पृशति एव स्पृश स्पृशोनुदुके क्विन् इति सूत्रमपि अस्माभिः पठितं पूर्वं स्पृशति अस्पृशत् स्पृशेत् इति रूपं भवतु वाचस्पति मृष मृष धातुः आमर्शने रूपं वदतु वाचस्पति मृष धातोः रूपम् उपदा मृषति ऋकारः मृषति all table तत् प्रथमपुरुषे एकवचनमेव okay मृषति आमर्शने आमर्शने किमर्थः आमर्शने इत्युक्ते स्पृश् धातुः कः अर्थः तदेव संस्पर्शने आमर्शने समानार्थकौ एव स्पृश स्पृश टू टच वृषपि टच एव किम् अभवत् स्पृश स्पृश सर्वत्र स्पृशति अस्पृशत् स्पृशतु स्पृशेत् वदतु मृष मृषते मृषति अमृषत् मृषतु स्मृशेत् चेतति तद्वदेव कृष् धातुः कृष् कृष् टू प्लो विलेखने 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 क्षम्यतां विलेखने टू प्लो द फील्ड कृषति भवादिगणे अपि वर्तते भवादिगणे कर्षति कर्षतः yes yes अस्मिन् गणे अपि वर्तते तत्र उभयपदी कृषति न तु कर्षति कर्षति भवादिगणे तत्रापि वर्तते कृष् धातुः अत्र उभयपदी कृषति न तु कर्षति कृषति वदतु राम कृषते अकृषत् कृषत् उभयपदी अकृषत् अकृषत कृषतु कृषताम् कृषेत् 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 कृषेत भवत् अस्माभिः अचिष्णु धातु ब्रुवो ह्यों भुवोङ्गो एतत् सूत्रं 6482 एरणायकाचो संयोग पूर्वस्य ऊष्णवोः सार्वधातुके तदपि दृष्टम् एतेषां सूत्राणां भेदः अपि कः प्रवर्तते एतत् सूत्रमपि वयं जानीमः विस्तारेण पठितं बहुवारं पठितं पूर्वमपि पठितं गतवर्गे अपि पठितं वाचस्पति राइट मेनी टाइम्स यू हैव स्टडीड दिस लर्न दिस इदानीं ऋकारान्त धातोः रूपसिद्धये एतत् सूत्रं भवति एतत् सूत्रम् आवश्यकं भवति रिङ् शयग् लिङ्क्षु रिङ् इति सन्धिविच्छेदं कृत्वा रिङ् श यग् लिङ्क्षु यग् लिङ्क्षु इत्युक्ते किं श इति इत्युक्ते त्वदादिगणविकरणप्रत्ययः यग् अनन्तरं लिङ् लिङ् लकारविषये यग् इत्युक्ते किं यक् यक् कदा भवति कस्मात् परः कदा सार्वधातुके
भावकर्मणोः भावकर्म यक् किल भावे प्रयोगे कर्मणि प्रयोगे धातोः कर्मणि परः सार्वधातुके प्रत्यये परे धातोः परः यक् प्रत्ययः भवति भावकर्मणोः तद्वत् लिङ् लकारः लिङ् इत्युक्ते असार्वधातुकलिङ् असार्वधातुकलिङ् इत्युक्ते आशीर्लिङ् आशीर्लिङ् विषये कर्मणि तथा भावे प्रयोगे श इत्युक्ते तुदादिगण विकरण प्रत्ययः अत्र अनुवृत्तिः अस्ति ऋतः क्षम्यतां ऋतः ऋतः इत्युक्ते ऋकारान्त धातुः अकृत् सार्वधातुकयोः इत्युक्ते असार्वधातुक न तु कृत् न तु सार्वधातुक न सार्वधातुक इत्युक्ते आर्धधातुक अत्र आर्धधातुकम् इति अत्र अत्र आर्धधातुकम् सारी क्षम्यताम् असार्वधातुकलिङ् इत्युक्ते किं तत् विधिलिङ् सार्वधातुक प्रत्ययः असार्वधातुकलिङ् इत्युक्ते किम् आशीर्लिङ् आशीर्लिङ् किल आशीर्लिङ् आशीर्लिङ्षु आशीर्लिङ् विषये तथा यक् प्रत्यये परे भावकर्मणोः यक् भवति किल श इति तुदादिगण विकरण प्रत्यये परे ऋकारान्त धातोः अन्त्यवर्णस्य ऋकारान्तस्य अङ्गस्य अङ्गाधिकारे वर्तते अतः अङ्गस्य 641 किल ऋकारान्तस्य अङ्गस्य अन्तिमवर्णस्य रिङ् इति उक्तम् अस्ति किल इत्युक्ते निच्छ इति परिभाषया अन्त्यवर्णः न तु सर्वस्य स्थाने सर्वस्य अङ्गस्य न तु न अङ्गस्य अन्तिमवर्णस्य ऋकारस्य स्थाने ऋङ् आदेशः ऋङ् इत्युक्ते रेपा प्लस् रि अनेकाल् आदेशः किन्तु ऋकारस्य अन्त्यस्य वर्णस्य स्थाने भवति सन्धिविच्छेदं कृत्वा रिङ् इति प्रथमा विभक्तिः एकवचनं तदेव आदेशः श यङ् लिङ्षु इति परसप्तमी एतेषु प्रत्ययेषु परेषु ऋकारान्तस्य अङ्गस्य ऋकारान्त धातूनां किं भवति कः आदेशः भवति तत्र रिङ् आदेशः भवति कदा भवति अत्र इ इति अस्ति यकारादि अत्र तुदादिगण विषये यकारादि प्रत्ययः नास्ति अतः न अत्र अस्माकं कृते अत्र न आवश्यकम् इदानीं यकारादि लिङ् इत्युक्ते आदधातुक लिङ् तत्र अस्ति याताम् अस्ति किल आदधातुक लिङ् तत्र यकारादि आदधातुक लिङ् प्रत्यये परे तत्र एव यकारः भवति अत्र नास्ति तुदादिगणे तस्य प्रयोजनं नास्ति अकृत् सार्वधातुकयोः इत्युक्ते न कृत् न सार्वधातुक इत्युक्ते असार्वधातुक इत्युक्ते आदधातुक लिङ् इत्युक्ते आशीर्लिङ् अस्माकं कृते एतदेव आवश्यकं किं तत् ऋकारान्तस्य अङ्गस्य ऋकारस्य स्थाने श गणविकरण प्रत्यये परे ऋङ् आदेशः भवति अतः यक् लिङ् विषये वयं चर्चां न कुर्मः यक् तु कर्मणि प्रयोगे भवति असार्वधातुक लिङ् तु आर्धधातुक विषये कस्मिन् विषये वयम् इदानीं चर्चां कुर्मः तुदादिगण धातूनां रूप सिद्धिः किल अतः श एव अस्माकं कृते अत्र द्रष्टव्यः श इति गणविकरण प्रत्ययः श प्रत्यये परे ऋकारान्तस्य अङ्गस्य अन्तिमवर्णस्य ऋकारस्य स्थाने ऋङ् इति अयम् आदेशः भवति अवगम्यते वा अंडरस्टैंड don't worry about other things which we are not interested. Don't spend unnecessary thinking about this. Focus only on what we are interested. सूत्राणां विश्वतो मुखम् इति लक्षणम् अस्ति किल न तु केवलं श विषये सर्व विश्वतो मुखम् अस्माकं कृते किम् अत्र किम् आवश्यकं तदेव नेतव्यं यक् तु कर्मणि प्रयोगे भावे प्रयोगे
असार्वधातुकलिङ्ग् इत्युक्ते आशीर्लिङ्ग् विषये, आशीर्लिङ्ग् लकार विषये तत्र अस्य सूत्रस्य प्रयोजनं तत्रापि अस्ति। अस्माकं कृते श इति घनविकरणप्रत्ययः, श तुदादिगणविकरणप्रत्ययः, श प्रत्यये परे ऋकारान्त अङ्गस्य रिङ् आदेशः। अत्र पश्यतु, मया लिखितमत्र यकारादि असार्वधातुकलिङ्ग् इत्युक्ते आशीर्लिङ्ग्। आशीर्लिङ्ग् तत्र एव लकारस्य आशीर्लिङ्ग् लकारप्रत्ययः प्रथमवर्णः यकारः भवति। अत्र यकारादि असार्वधातुकलिङ्ग् इत्युक्ते आशीर्लिङ्ग् इति ज्ञातव्यं भवतु। तद्विषये वयं चर्चां न कुर्मः, अस्माकं विषयः न इदानीं। श प्रत्यये परे तदेव आवश्यकं। श प्रत्यये परे, श इति तुदादिभ्यः शः, श प्रत्यये घनविकरणप्रत्यये परे ऋकारान्त धातोः रिङ् आदेशः भवति। Final rikara of a dhatu will be replaced by a ri when it is followed by sha. Up to that, it's what is required. Yak yakaradi ashiling pratyaya bhavatu. Chintam mastu. Ring iti ngitvat antyadeshah ngiccha iti paribhashaya antyasya varnasya sthane ri adeshah bhavati. इदानीं पश्यतु उदाहरणं मृङ् धातु। मृ धातु प्राणत्यागे इत्युक्ते किं? मरणं, डै। मृ धातुः दिवादिगणे अपि अस्ति। दिवादिगणे किं रूपं मृ धातोः वदतु? चिन्तयामि, एतत् सूत्रं तत्रापि अस्माभिः दृष्टं दिवादिगणे। प्लीस् चेक्। दिवादिगण मृ धातोः रूपं किं वदतु? यस्, मार्यते। मार्यते। कथं मार्यते? मृ प्लस् ते दिवादिगणे सार्वधातुकप्रत्यये परे विकरणप्रत्ययः शन्। म्रियते। शन् शन् प्रत्यये परे, क्षम्यताम्, एतत् सूत्रं तत्र न भवति, अन्यत् सूत्रं भवति। मृ प्लस् शन् प्लस् ते किं भवति तत्र? अङ्गकार्यं मर् भवति वा? अङ्गकार्ये मर् न म्रि। अङ्गकार्ये म्रि। कथं भवति म्रि? दिवादिगणे अस्माभिः दृष्टं। दिवादिगणे तत्र अस्ति ऋकारान्त धातुः, मृ धातुः आत्मनेपदी। दिवादिगण दिवादिगण आत्मनेपदी धातूनां रूपं कर्मणि रूपवत् भवति। तत्र शन् इति प्रत्ययः अस्ति। यथा मन् धातुः मन्यते, मन्येते, कर्तरि अपि मन्यते इति रूपं, कर्मणि अपि मन्यते इति रूपं। मन् प्लस् यक् प्लस् ते मन्यते, मन् प्लस् शन् प्लस् ते मन्यते। तत्र रूपम् एतावत् दृश्यते। तद्वत् म्रि धातुः अपि तत्र मृ प्लस् शन् प्लस् ते कर्तरि किं रूपं? क्षम्यतां, तत्र एतत् सूत्रं न भवति। तत्र किं सूत्रम् अस्माभिः दृष्टं? तत्र दिवादिगणे अस्माभिः एतत् एषः धातोः लट् रूपम् अन्यानि रूपाणि अपि, अन्यलकाररूपाणि अपि दृष्टानि एव। वदतु, मृ प्लस् शन्, एतत् अस्य सूत्रस्य प्रसक्तिः न भवति। किमर्थं न भवति? अत्र यक् इति उक्तं, न तु शन्। श प्रत्यये परे, यक् प्रत्यये परे, असार्वधातुक लिङ् लकारे प्रत्यये परे शन् इति न उक्तं। शन् इति प्रत्ययस्य य एव अवशिष्यते, किन्तु एषः न तु यक्, य। अतः मृ रि न भवति अत्र, किल? अस्य सूत्रस्य प्रसक्तिः न भवति। अन्यत् सूत्रं भवति। किं तत्? तद्दृष्टं। तत्सूत्रमेव तुदादिगणे अपि विस्तारेण पुनः एकवारं दृष्टं। वाचस्पति, you understand what I'm telling? We have seen that sutram there. That sutram in this conjugation also for the last few classes we have been seeing. Mr.
वदतु किं भवति किं तत् रूपं मृ It's not Mariate. मार्यते Yes. कथं मार्यते नो तत्र अपित् म्रियते एषः प्रत्यय अपित् भवति एकनिमिषं मृ धातुः द्विवादिगणे अस्ति इति चिन्तयामि एकनिमिषं चिन्तनीयं द्विवादिगणे अस्ति वा द्विवादिगणे अस्ति इति मम एकनिमिषं द्विवादिगणे अस्ति वा मृ धातु my memory tells but I'm not sure मरीयते क्षम्यतां मृ धातुः द्विवादिगणे नास्ति तत्र अन्यः धातुः अस्ति किं तत् न स्मरामि मया विस्मृतं क्षम्यतां मृ धातुः द्विवादिगणे नास्ति क्षम्यतां नास्ति मार्यते तत्तु अस्य धातोः निजन्तरूपं मारि मारयति भवति मृ प्लस् निच् मारयति इत्युक्ते कास् टु डै मीन्स् इत्युक्ते किल् मृ प्लस् निच् मारि मारि मारे मारय मारयति निजन्तरूपं मारयति क्षम्यतां मृङ् धातुः अस्मिन् गणे एव वर्तते तु द्विवादिगणे न वर्तते क्षम्यतां नास्ति मया विस्मृतं किं तत् इति क्षम्यतां भवतु त्वदादिगणे एव वर्तते मृङ् धातुः अस्य धातोः लट् रूपम् इदानीं पश्यामः मृङ् धातुः प्राणत्यागे मृ प्लस् लट्लकारे लट्लकार प्रथमपुरुषे एकवचनरूपं मृ प्लस् ते किं भवति मृ प्लस् ते Comes अग्रिमसोपानं किम् Udadhyah Shah. सार्वधातुके कर्तरि सार्वधातुके कर्तरि। दुदादिभ्यः शः इति 3177 किल 77 Yes. yes 3177 sorry I thought this some dhatu was there in fourth conjugation my memory failed okay not that one dhatu only okay tudadibhyah shah anantaram something my mind connected but it's a bit went wrong okay mru plus sha plus te इदानीं किं भवति मृ अस्य सूत्रस्य 7 to ऐषय लिङ्क्षु 7 to 50 sorry 28 तेन किं भवति तेन म्रि भवति म्रि रिङ् आदेशं कृत्वा ऋकारस्य स्थाने रेपा प्लस् इ म्रि अनन्तरं किं भवति इदानीम् अत्र विवर्णान्त धातोः परः अजादि प्रत्ययः विवर्णान्त धातुः मकार प्लस रेप प्लस ई प्लस एन् सन्धिः भवति वा न एरणेकाचो असंयोग पूर्वस्य न किमर्थम् इकारात् पूर्वः संयोगः अस्ति न तु असंयोगः न तु अनेकाचः अपि अत्र अतः किं भवति इकारस्य स्थाने इयङ् आदेशः भवति इयङ् आदेशं कृत्वा रूपं भवति म्रियते अवगम्यते म्रिय य प्लस् अ य म्रियते म्रियते म्रियेते इति रूपं राम भवान् वदतु लट्लकार रूपाणि म्रियते आत्मनेपदी
म्रियते म्रियते म्रियेते म्रियते म्रियेते म्रियन्ते म्रियसे म्रियेथे म्रियध्वे म्रिये म्रियावहे म्रियामहे वदतु मृ धातोः कर्तरी लट् रूपं म्रियते म्रियते म्रियन्ते कर्मणि मृ प्लस कर्मणि अपि भावकर्मणोः आत्मनेपद प्रत्ययः एव भवति 1313 चिन्तयामि भावकर्मणोः आत्मनेपद प्रत्ययः इदानीं किं भवति कर्मणि प्रयोगे कर्तरी सार्वधातुके क्षम्यतां यक् कर्मणि भावकर्मणोः सार्वधातुके यक् यक् भवति यक् तत्रापि एतत् सूत्रम् एव यक् प्रत्यये परे यक् प्रत्यये परे मृ ऋकारस्य ऋङ् आदेशः म्रि प्लस यक् प्लस ते म्रियते अत्रापि रूपं म्रियते अत्र पश्यतु कर्तरी रूपमपि म्रियते कर्तरी कर्मणि रूपमपि यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः मृ य इति तत्र दृष्ट्वा अहमपि बहुवारं चिन्तयामि दिवादिगणधातुः न तु दिवादिगणः तुदादिगणधातुः तत्र रिङ् आदेशेन यकारः दृश्यते रिङ् आदेशेन न तु रिङ् आदेशः भवति तेन यङ् आदेशः भवति तेन यकारः दृश्यते कर्मणि प्रयोगे यक् अस्ति म्रियते किन्तु अत्र कर्तरी रूपमपि म्रियते कर्मणि रूपमपि म्रियते एव अतः सर्वेषु लकारेषु रूपाणि कर्तरि वा कर्मणि वा समानानि एव किल इदानीं राम भवान् वदतु लङ् रूपं लङ् कर्तरि अम्रियत अम्रियेताम् अम्रियन्त अम्रियताः अम्रियेथाम् अम्रियध्वम् अम्रिये अम्रियावहि अम्रियामहि सम्यक् उक्तवान् वचस्पति लिङ् रूपं मृधातोः लिङ् रूपं म्रियतां म्रियेतां म्रियन्तां म्रियस्व म्रियेथां म्रियध्वं म्रियै म्रियावहै म्रियामहै वेरी गुड लिङ् रूपं म्रियेत म्रियेयातां म्रियेरन् म्रियेथाः म्रियेयाथां म्रियेध्वं म्रियेय म्रियेवहि म्रियेमहि तद्वत् एषः दृङ् धातुः अपि दृङ् ङित्वात् अनुदातङतः आत्मनेपदं किल अतः धातुः दृङ् धातुः आत्मनेपदी भवति आपूर्वक प्रायेण आ उपसर्गः दृश्यते आ प्लस तृ प्लस लट् रूपं किं भवति वदतु वचस्पति द्रव्यः आ प्लस दृ प्लस ते रूपं वदतु लट् रूपं लट् लकार प्रथम पुरुषे एकवचन रूपं किम् अद्रियते आद्रियते ऋकारस्य आद्र कर्तरि सार्वधातुके तदादिभ्यः श भवति 3177 अनन्तरं रिङ् श यङ् लिङ्क्षु सूत्रेण रिङ् आदेशः तेन आद्रि अनन्तरं 6472 जिष्णु धातु भ्रुवोः यङ् भवो तेन यङ् आदेशः भवति रूपम् अन्ते आद्रियते रेस्पेक्टेड् आद्रियते राम भवान् लङ् रूपं वदतु आद्रियते आपूर्वक दृङ् धातोः लङ् रूपम् आद्रियत आद्रियेताम् आद्रियन्त आद्रियथाः आद्रियेथाम् आद्रियध्वम् आद्रिये आद्रियावहि आद्रियामहि अत्र अट्टहं भवति
लङ् रूपम् अ प्लस् आटश्च वृद्धिः तत्रापि आ एव भवति आ एव अतः रूपाणि सुलभानि एव लङ् रूपाणि आद्रियत आद्रियतम् आद्रियन्त इति अत्र ज्ञातव्यम् इदानीं न आवश्यकं ज्ञातव्यं तु आशीर्लिङ्ग् विषये न आवश्यकं यद्यपि मया लिखितम् अत्र ज्ञातव्यं किन्तु तदादिगणे चिन्तयामि न आवश्यकं तत्र अर्धधातुक अर्धधातुक तत्र आशीर्लिङ्ग् लकार असार्वधातुक लिङ् इति उक्तः किल कीदृशः लकारः आर्धधातुक लकारः इत्युक्ते आर्धधातुक लिङ् लकारः इत्युक्ते आशीर्लिङ् तदेव उक्तमस्ति अत्र भवतु इदानीं ऋकारान्तधातवः ऋकारान्तधातवः तस्य ऋकारान्तधातूनां किं भवति एतद् पूर्वं दृष्टं ऋकारान्तधातोः ऋकारस्य स्थाने इत् इत्युक्ते इकारः अत्र तकारः तपरः तत्काल न तु क्षम्यताम् उच्चारणार्थम् अत्र अस्ति तकारः उच्चारणार्थमेव अस्ति इकारः आदेशः ऋकारस्य स्थाने भवति यदा ऋकारस्य स्थाने अन्वर्णः आदेशः भवति तत्र उरण्ड्रपरः इति सूत्रेण रेपः अपि अनुबध्यते तेन इर् आदेशः भवति इदानीं पश्यतु ऋकारान्तस्य धातोः अङ्गस्य इकारादेशः इकारादेशः इत्युक्ते इर् आदेशः भवति ऋकार which is the final letter of the dhatu gets I आदेशः तकार is only for उच्चारणार्थं तकारः वर्तते अत्र उरण्ड्रप इति सूत्रेण रेपस्यापि आदेशेन सह रेपस्यापि भवति यदा अन्वर्णः अन्वर्णस्य स्थाने यदा रेपः यदा ऋकारस्य स्थाने अन् आदेशः भवति तत्र रेपः परः भवति उरण्ड्रपरः इदानीं श्रृ ऋकारान्त धातुः अस्मिन् न तु अस्मिन् क्षम्यताम् एतत् सूत्रं पूर्वं दृष्टं यत् यानि उदाहरणानि तत्र सन्ति तदेव अत्र वयं पुनः लिखितं क्षम्यताम् इदानीं दीर्घादेश दीर्घादेश भवति दीर्घादेश कदा भवति my notes in this sutra न तु दीर्घादेश दीर्घ ऋकारस्य स्थाने ऋतः न तु ऋतः दीर्घ ऋकारान्तस्य स्थाने इर् आदेशः right this example already we have seen this example it is not relevant for us so I'm deleting this example it's okay I'm deleting घृ धातुः कस्मिन् गणे वर्तते घृ धातुः कृ धातुः कस्मिन् गणे एव पूर्वं दृष्टम् अस्मिन् गणे एव वर्तते तस्य रूपं किं पश्यतु इदानीं ऋकारान्त धातोः रूपाणि तत्र गृ प्लस् यक् प्लस् ते किं भवति ऋकारान्तस्य अङ्गस्य धातोः अन्तिमवर्णस्य इर् आदेशः भवति तेन गिर् कर्मणि प्रयोगे अत्र कर्मणि रूपं कर्मणि उदाहरणम् अत्र उक्तम् अस्ति तदपि न आवश्यकं कर्तरि एव आवश्यकम् एकनिमिषं श प्लस् तिप् किमर्थं कर्मणि रूपं न आवश्यकं गृ धातुः उदादिका धातुः एव श भवति अत्र ऋतः धातुः इति सूत्रेण उरण्ड्रपरः तेनापि गिर् आदेशः भवति गिर् प्लस् श प्लस् तिप् गिर् प्लस् श प्लस् तिप् अत्र गिर् यद्यपि ऋकारस्य इर् आदेशः भवति तथापि गिर् इति शब्दस्य धातुसंज्ञा अस्ति एकदेशविकृतम् अनन्यवत् इति परिभाषया अंडर्स्टैंड even though one letter has changed but it still is ananya ekadeshviकृतम् अनन्यवत् it is say dhatu इदानीं पश्यतु धातोः अन्ते किम् अस्ति रेपः
रेपः अस्ति गिर् प्लस okay, that is, then this will not apply. Gir plus a plus t, this will not apply. Gir plus a plus t, girati, tadeva rupam. You are doing only kartari, not karmani. Girati, girataha, giranti. Understand? Simple one, already we have seen before. Though example was given, then now I shall Girati, tadvat, kru dato rupam api. Kru plus sha plus tit kartari rupam, girati. So girati atra asti, girati maya likita proof. Girati, girataha, giranti. Kirati, kirataha, kiranti. Okay. So I think these examples are fine for us. The sutram already you have seen. So in detail. So we take only the example. Udaharanani, this is 1 and this is 2. So Rukaranta dhatoho iradesham krutva etani rupani. Right? Girati, kirati iti rupani. Juru na avashyakam, not required. You have any doubt, Rama? No, Yes. 8 to 76 7. not apply. 8 to That 77 will not apply. apply padante vartamanasya. Oh. रेपः रेपान्त धातोः वकारान्त धातोः पदान्ते वर्तमानस्य पदायाः इकः दीर्घः भवति अथवा अलिपरे दीर्घः भवति अत्र न भवति अत्र तु श इति अजादिप्रत्ययः एव अस्ति किल तत्तु पदान्ते रेपः पदान्ते नास्ति परवर्णः अपि तु व्यञ्जनवर्णः अतः गिरति गिरतः किरति किरतः इति रूपम् अंडर्स्टैंड राइट इदानीं वाचस्पति री धातोः रूपं वदतु पूर्वमपि दृष्टं पुनः एकवारं री धातोः लट् रूपं सार्वधातुकरूपाणि रियति यति यतः यत अर्यत् अर्यत् रियतु रियेत् रियेत् अत्र किं भवति री प्लस् श प्लस् तित् अनन्तरं यतिष्णु धातु ब्रुव यङ् वङ् सूत्रेण इयङ् आदेशः भवति तेन रियति किल अंडर्स्टैंड व्हाट सूत्रम अप्लाइज अतिष्णु धातु ब्रुव हो यङ् वङ् 6477 राम यूटल भवान् वदतु पी धातोः रूपाणि पियति अपियत पियतु पियेत् धी धातोः रूपं धी धारणे वाचस्पति धियति अध्यर्थ धियतु येत् राम क्षी धातोः रूपाणि निवासगत्योः निवास इज टू स्टे गति इज मूवमेंट क्षीयति अक्षीयत क्षीयतु क्षीयेत् वाचस्पति नेक्स्ट वन गु धातु उवर्णान्त धातुः गुवति गुवति गुवत् गुवतु गुवेत् गुवेत् अत्रापि उवङ्गादेशः अतिष्ठो धातु ब्रुवं एवं रम ध्रु ध्रुं धातु ध्रु एव तु ध्रुं परस्मैपदी ध्रुवति अध्रुवत् ध्रुवतु ध्रुवेत् वाचस्पति कुं शब्दे टू मेक साउंड वति कुवत् कुवतु कुवेत् नु स्तुति स्तवने नौमि कम्स नौमि नमस्कारः नमस्करोमि रमा धात्वादेशे नोनः तेन दन्त्यादेशः अनन्तरं नु प्लस
Sha plus tip. Nuvati. Not nuvati. Nuvati. Uvang adesha. Oh. Nuvati. Nuvati, anuvat, nuvatu, nuvet. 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 Rama. Vachaspati. Vidhunane. Du. Bhavati. Hraswa. क्षम्यताम् ह्रस्वदेश 6477 एव सूत्रेण अस्वादेश. Iyang uvang adesha. Iyang uvang. उवर्देश Ivarnanta dhatu. Ivarnanta dhatu nam. Iyang adesha. Uvarnanta dhatu nam. Uvang adesha bhavati. Kada ajado pratyaya pare. Vachaspati. Dhu. Dhuvati. Duvati. Dhuvat. Yes. Hmm. Dhuvat. Dhuvatu. Ved. Shu dhatu. Prerane. Rama. सुदति Suvati. असुदत् सुवति Hmm. असुवत् सुवतु Suvati. सुवेत् Suvataha. Asuvatu. Yes. Mridhatu. Idanimeva drishtam. Rama. Ringshat. Yang म्रियते lingshu. म्रियते Mriyate. अम्रियत Amriyata. म्रियताम् म्रियेत Mriyeta. Rama. Pring dhatu. Atmanepadi. Nyit. प्रियते Sorry, Vachaspati, not Rama. I'm telling Rama. Okay. Vachaspati. Yeah. Priyate. Apriyata. Yatam. Priyeta. Dring dhatu. Yada drishtam dring dhatu. Vachaspati. Apurvaka. Adriyate. Adriyate. Adriyata. Adriyata. Okay. Apurvaka. Adyatam. Adriyeta. Vachaspati. Dring dhatu. Dring. मी Vachaspati. Oh. Atmanepadi. Driyate. Driyate. Adriyata. Driyatam. Driyeta. Rama. Kru. Parasmepadi. Kru Kru plus sha. क्रियते Kriyate. अक्रियत Kriyate va. Katham kriyate bhavati? Rukaranta dhatu. Rutaha id dhatoho. ओह Kir bhavati. Kir plus sha plus tip. Kirati eva. Katham kriyate? क्रियते Kirati. sorry क्षम्यताम् अकिरति अकिरत् किरताम् Kiratu. किरतु किरेत् Kiret. Tadvat gru dhatoho rupam. Girati. गिरति Agirata. अगिरत् गिरतु गिरेत् Giret. Sarve rikaranta dhatavah drishtaha. Antaram yani sutrani vatati tadrishtam ekam nutana sutramapi eva asti shemuchadinam tato agami kakshayam pashyamaha. Okay. I sent the document already to you. Please go through. Om Purnamadav Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om. See, we have done lots of practice. You are not supposed to forget, even in dreams. So much practice we have done. Even if you forget, yes then it means you have to work at your end. Nobody will Yes. make you do all the dhatus. The form will be boring. But in spite of, I don't feel boring. I don't know about you. not boring very nice
making you do again, do, say. I don't know whether you are enthusiastic, but I enjoy doing it. Okay. Yes. Thank you so much. Very You're nice. welcome. Yes, sir.